ओम मुनित्रयं नमस्कृत्य तदुक्तैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य परिभाषाप्रकरणे भवामः। अस्य प्रकरणस्य तत्र 13 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः तस्मादित्युत्तरस्य इति परिभाषा पठिता, इति सूत्रपरिभाषा पठिता। तस्मिन् सूत्रेपि तस्मात् इत्यनेन पञ्चम्यन्तानि पदानि शास्त्रे यानि वर्तन्ते, नाम सूत्रेषु पञ्चम्यन्तानि यानि पदानि वर्तन्ते तेषां पञ्चम्यन्तानां पदानाम् अवगमनं भवति। नाम तेषां पञ्चम्यन्तानाम् अनुकरणार्थम् अत्र तस्मात् इति पदं पठितं वर्तते इति स्पष्टता कृता। सा च व्यवस्था तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यत्रापि समाना एव आसीत्। तद्वत् सापि व्यवस्था अत्रापि अस्माभिः सा व्यवस्था दृष्टा। ततश्च पञ्चमीनिर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य परस्य ज्ञेयम् इति सूत्रार्थः दृष्टः। तत्र आसीनः अपि च द्वीपम् इत्यादीनि उदाहरणानि दृष्टानि। तत्रैव तस्मादित्युत्तरस्य इत्यस्मिन् सूत्रे उत्तरस्य इति कुतः उच्यते इति चेत्, नाम पञ्चम्यन्तेन यन्निर्दिष्टं तस्मात् उत्तरतः नाम तस्मात् परतः विद्यमानस्य एव तत्र कार्यं भवति, ततः पूर्वस्य विद्यमानस्य तु न भवति इति तत्र तिङ् इति सूत्रमादाय अग्निमीळे ईळे अग्निम् इत्याद्युदाहरणेषु उत्तरस्य इति पदस्य सङ्गतिः कृता। तदनन्तरम् अव्यवहिते एव नाम पञ्चम्यन्तनिर्दिष्टात् अव्यवहितत्वे सत्येव परतः विद्यमानः यः वर्तते तस्य एव तत्र आदेशः अथवा कार्यं भवति इति अस्माभिः दृष्टम्। अतः तत्र अव्यवहिते इति सूत्रार्थ द्वारा उत प्रस्थानम् इत्यत्र उदस्थास्तम्भोः पूर्वस्य इत्यनेन सूत्रेण पूर्वसवर्णं न भवति। परन्तु कुतः? यतः मध्ये प्र इति अस्ति, परन्तु उत्प्रस्थानम् इत्येव भवति। तत्र यत्र उदः साक्षात् अव्यवहितः तत्र परतः अव्यवहितत्वे तत्र परतः भवति स्था इति, तस्य एव पूर्वसवर्णत्वेन तत्र उत्थानम् इति रूपं सिद्ध्यति। स च अयं विषयः अतिविस्तरेण प्रक्रियाज्ञानपूर्वकम् उदस्थास्तम्भोः पूर्वस्य इत्यत्र सूत्रे भविष्यति। अयं च विषयः दृष्टः। तदनन्तरम् अस्माभिः अलोन्त्यस्य इत्यस्य सूत्रस्य आरम्भः कृतः। अलोन्त्यस्य इत्यस्य पदविभागः, पदच्छेदः, अत्र केषां पदानाम् अनुवर्तनं तद्, अपि च षष्ठीनिर्दिष्टस्य अन्त्यस्य एव अलः आदेशः स्यात्, अन्त्यस्यालः आदेशः स्यात् इत्युक्तम्। अतः तत्र समग्रस्य स्थाने नाम षष्ठीस्थाने योग इति नियमात् सर्वस्यापि स्थाने सः आदेशः न स्यात्, परन्तु षष्ठ्या निर्दिष्टः यः वर्तते तस्य यस्य निर्दिष्टः नाम षष्ठ्यन्तं पदम् आदाय यस्य निर्देशः कृतः वर्तते तस्य निर्दिष्टस्य अन्त्यस्य एव अलः आदेशो भवति इति तत्र उक्तम्। अतः तद् यद् इत्यादिषु दकारस्य अन्त्यस्य स्थाने एव तत्र इति आदेशो भवति। अतः सः, यः सः इत्यादीनि रूपाणि सिद्ध्यन्ति इति एतावत्पर्यन्तम् अस्माभिः 13 पाठे विचारितम्। इतः परं प्रकरणस्यास्य 14 पाठः भवति आरब्धः। तस्मिन् पाठे
त्यदादिनामः क्षन्तव्यः अलोन्त्यस्य इत्यस्य एव सूत्रस्य प्रत्युदाहरणादिविचारः अस्माभिः अग्रे क्रियते अथवा तत्र विद्यमानानां पदानां सूत्रे वा सूत्रार्थे वा विद्यमानानि यानि पदानि सन्ति तेषां पदानां प्रयोजनम् इतः परम् अस्माभिः चिन्त्यते। गतपाठे व्याख्यायाः अन्तिमा पङ्क्तिः एवमासीत् त्यदादीनामः यः सः इति। तदुत्तरम् अधुना अस्माभिः अत्र चर्च्यते। अग्रे अस्ति आदेश इति किम् आर्धधातुकस्येट् तृचः ऋकारात् पूर्वो मा भूत् इति। नाम सूत्रार्थे पश्यन्तु किमुक्तं षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात् इत्युक्तम्। अयञ्च आदेशः कुतः लब्धः नाम आदेशः इत्यर्थः कुतः लब्धः इति चेत् षष्ठीस्थानयोगः इत्यतः षष्ठी इति अनुवृत्त्या आगतं खलु। षष्ठीस्थाने योगः भवति इति अस्माभिः ज्ञातं पूर्वं। स्थानं नाम प्रसङ्गः। प्रसङ्गः नाम तत्र कश्चन निवर्त्यः भवति, कश्चन निवर्तकः भवति। यः निवर्त्यः भवति सः स्थानी, यः निवर्तकः भवति सः आदेशः। अतः षष्ठीश्रवणवशादेव आदेशः इत्यपि अर्थः सूत्रे लभ्यते। स च परम्परया षष्ठीस्थानयोगः इत्यतः एव अत्र आगच्छति, इत्यतः एव लभ्यते। निवर्त्यनिवर्तकत्वे सत्येव तत्र निवर्त्यनिवर्तकत्वे भवतः एव षष्ठ्याः प्रसङ्गे इति च विषयः अस्माभिः तत्र विस्तरेण षष्ठीस्थानयोगः इति सूत्रपठनसमये शराणां स्थाने दर्भाणां प्रसङ्गे शरैः प्रस्तरितव्यम् इत्यादि निदर्शन द्वारा अथवा इत्यादि दृष्टान्तद्वारा सः विषयः अस्माभिः तत्र सूक्ष्मतया चर्चितः। अधुना अत्र तत एव वस्तुतः आदेशः इति अर्थः सूत्रस्य मध्ये लब्धः वर्तते। किं षष्ठीनिर्दिष्टस्य अलस्य षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात् इति। तत्र अलः इति अलः आदेशः नाम आदेशः स्यात् इत्युच्यते। षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः स्यात् इति नोच्यते, परन्तु अलः आदेशः स्यात् इत्युच्यते। यदि आदेशः नोच्येत तर्हि किं स्यात् इत्यस्ति अत्र विषयः चिन्तनीयः। चिन्त्यतां यदि आदेशः इति सूत्रार्थकरणसमये नोच्येत तर्हि षष्ठीनिर्दिष्टस्य अन्त्यस्य स्यात् इति सूत्रार्थः स्यात्। तर्हि यत्र षष्ठ्यन्तनिर्दिष्टत्वेन अथवा षष्ठ्यन्तनिर्दिष्टेन यत्र स्थाने योगोऽपि वर्तते, स्थाने इत्यस्य योगः अपि वर्तते, तत्र तु अलोन्त्यस्य इति परिभाषा उपस्थास्यते एव, नाम एषा परिभाषा तत्र उपतिष्ठते एव। परन्तु यत्र अस्य स्थाने कश्चन भवतु इति एतादृशः अर्थः नास्ति अपि षष्ठ्याः श्रवणेन एतादृशः अर्थः यत्र नापि लभ्यते, तत्रापि नाम तादृशेषु स्थलेषु अपि तर्हि तत्र एतादृशी अस्माकम् अस्पष्टता स्यात्। नाम अत्र षष्ठीनिर्दिष्टं यद्वर्तते तस्य स्थाने आदेशः भवतु वा अथवा तस्य पुरतः वा पृष्ठतः वा क्वचित् आगत्य सः तिष्ठतु वा यः उक्तः। तर्हि आदेशः इत्यस्य पदस्य अभावे का आपत्तिः इति चेत् तद् अग्रे कथयति। अग्रिमम् उदाहरणं दृष्ट्वा स्पष्टं भविष्यति।
किं कथयति तत् पश्यन्तु। आर्धधातुकस्येट् त्रिचः ऋकारात् पूर्वो मा भूत् इति। नाम आर्धधातुकस्य यः इडागमः उक्तः केन सूत्रेण? आर्धधातुकस्य इड्बलादेः। पूर्वं क्वचित् उदाहरणानां तत्र प्रदर्शनसमये इदं सूत्रम् अस्माभिः सामान्येन दृष्टं श्रुतं। किमुच्यते? आर्धधातुकस्य इडागमः भवति। तत्रापि आर्धधातुकस्य इति षष्ठी वर्तते। समीचीनं। तत्र षष्ठी तु अस्ति, परन्तु तत्र स्थाने योगाषष्ठी नास्ति। स्थाने योगाषष्ठी सर्वत्र न भवति इति च अस्माभिः पूर्वं पठितम्। उदुपधायागोहः इत्यादि ऊदुपधायागोहः इत्यादि सूत्रपठनवेलायां विस्तरेण तज्ज्ञातम्। अत्र तु आर्धधातुकस्य कश्चन उच्यते। कः उच्यते? इट् इति उच्यते। स च इट् आदेशः नास्ति, सः इट् आगमः वर्तते। एतादृशं किमपि एकम् उदाहरणं पूर्वमपि अस्माभिः पठितमासीत्। पठिता अथवा लेखिता किमपि एतादृशम् उदाहरणं कस्मिंश्चित् प्रसङ्गे दृष्टमासीत्। अतः अत्र एकम् उदाहरणं स्वीकर्तव्यं, त्रिजन्तं। पठिता इत्येव उदाहरणं स्वीकुर्मः। पठिता इति पुल्लिङ्गे प्रथमाविभक्तेः एकवचने प्रयोगः भवति। यद्यपि पठधातोः लोटलकारे प्रथमपुरुषे एकवचने अपि पठिता इति रूपं भवति, परन्तु तन्नात्र विवक्षितम्। अत्र उदाहरणेन यदुदाहरणं मया प्रस्तूयमानं वर्तते, तेन उदाहरणेन पठिता इति ऋकारान्तस्य शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपं तत्र विवक्षितम् अस्ति। एवं तर्हि पठ इति धातोः त्रिच् इति प्रत्ययः नुल् त्रिचौ इत्यनेन त्रिच् ततः आर्धधातुकस्य इडबलादेः इत्यनेन इडागमः भवति। आर्धधातुकसंज्ञा कः अस्ति अत्र? त्रिच्। स च वलादिः अस्ति। कुतः? तस्य आदौ वल् प्रत्याहारस्थः वर्णः वर्तते त इति। त इति वल् प्रत्याहारे अन्तर्भवति। अतः तत्र अस्य त्रिचः इडागमः भवति। त्रिच् अस्ति इट्, क्षन्तव्यम्, इट् अस्ति टित्। अतः टित्वात् आद्यन्तौ टकितौ इति परिभाषा बलात् अस्य त्रिचः आद्यवयवत्वेन एषः इट् आगत्य तिष्ठति। एवं किल? अतः पठ इ त्रि पठित्री इति मूलशब्दः भवति। स्वादिकार्याणि विधाय पठिता इति प्रथमाविभक्तेः एकवचने भवति पुंलिङ्गे। स्त्रीलिङ्गे पठित्री, नपुंसकलिङ्गे पठितृ इति। तत्र अस्माभिः दृष्टम् इट् इति अत्र आदेशः नास्ति। अवगम्यते वा न वा? इट् इति अत्र आगमः वर्तते। तस्य आगमत्वं च आद्यन्तौ टकितौ इति परिभाषया एव सिद्ध्यति। कुतः? तया किमुच्यते? आद्यवयवः स्यात्, अथवा कित् अस्ति यदि तर्हि अन्तावयवः स्यात्। एवं वा न वा? तर्हि यदि तत्र अलोन्त्यस्य इति परिभाषायाः अर्थकथनवेलायां षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात् इति नोच्यते। आदेशः इति नोच्येत यदि षष्ठीनिर्दिष्टस्य अन्त्यस्य एव स्यात् इत्येव यदि उच्येत, तर्हि पठतृ इत्यवस्थायां यः इडागमः वर्तते सः अपि तत्र कस्य उक्तः वर्तते? आर्धधातुकस्य उक्तः वर्तते। आर्धधातुकः कः वर्तते? त्रिच्। त्रिचः अपि तृ इति अवशिष्यते। तृ इति आर्धधातुकः वर्तते। तस्य यः अन्त्यः वर्तते, तृ इत्यत्र अन्त्यः कः वर्तते? ऋ इति।
नाम आद्यन्तौ टकितौ इत्यतः पूर्वं तत्र अलोन्त्यस्य इत्यनया परिभाषया तत्र कश्चन नियमः क्रियेत। यदि आदेशः इति न पठ्येत तर्हि षष्ठीनिर्दिष्टस्य कः अस्ति त्रिच्, तस्य कः उक्तः? इदानीम् आदेशः उक्तः इति तु नास्ति, सूत्रे आदेशः इति नास्ति अधुना। समीचीनं। तर्हि तस्य कः उक्तः? तस्य इट् उक्तः। स च इट् अलोन्त्यस्य इति परिभाषाबलात् यः अन्त्यः वर्तते, त्रिचि अन्त्यः कः वर्तते? ऋ। चकारः नास्ति, कुतः? सः तु इत्संज्ञत्वात् गच्छति, तृ इत्येव वर्तते। अतः अन्त्यः कः वर्तते? ऋ वर्णः वर्तते। अतः अस्य अन्त्यस्य ऋ वर्णस्य, नाम अस्य ऋ वर्णस्य एव अत्र इट् भवतु इति तु एतावत् कार्यं तु वक्ष्यते केन? अलोन्त्यस्य। ततः परम् अत्र आद्यन्तौ टकितौ इति परिभाषा उपस्थिता भविष्यति। तर्हि आद्यन्तौ टकितौ अत्र तृ इत्यस्य इडागमं न करिष्यति, परन्तु तृ इत्यत्र तकारोत्तरवर्ति अन्त्यः वर्णः यः तृ इत्यस्य वर्तते ऋ इति, तस्य ऋ वर्णस्य आद्यवयवत्वेन इटं स्थापयिष्यति। आद्यवयवत्वेन यदि इट् आगतः तर्हि का स्थितिः भविष्यति? पठ त इ रि, पठति रि। अवगम्यते वा न वा? ततः पठति रि इत्यवस्थायां ति इत्यत्र इकः स्थाने यण्, पठतयरि पठचिर् किम् उदाहरणं? पठचिर्, तस्य प्रथमाविभक्तेः एकवचने पठत्या इति अनिष्टः प्रयोगः भविष्यति। सोऽयम् अनिष्टः प्रयोगः पठत्या इति न स्यात्। अतः अपि पठत्या इति अनिष्टः प्रयोगः कुतः न स्यात्? यतः तत्र यदि तृ इत्यस्य आद्यवयवत्वेन इट् कृतः स्यात् तर्हि तु पठितृ इति शब्दस्य पठिता इत्येव रूपं भविष्यति। तृ इत्यस्य च आद्यवयवत्वेन इट् कदा स्थास्यति? यदा अलोन्त्यस्य इत्यत्र आदेशः इति सूत्रार्थपठनसमये अर्थः करिष्यते। आदेशः इति कथनेन तु अलोन्त्यस्य इत्यस्य अत्र प्रवृत्तिरेव न भविष्यति। कुतः? यथा इट् नादेशः। कुतः आदेशः न? यथा आदेशः यदि स्यात् तर्हि स्थानिनः निवृत्तिं कुर्यात्, तर्हि त्रिचः निवृत्तिं कृत्वा एव सः तिष्ठेत्, परन्तु तथा नास्ति। तर्हि निवृत्तिं कुर्यात् इति भवन्तः चिन्तयेयुः। निवृत्तिं कुर्यात् कुतः न कार्यते इति चेत् आद्यन्तौ टकितौ अस्ति। आद्यन्तौ टकितौ त्रिचः निवृत्तिं कर्तुम् अवसरमेव न ददाति। सः तु वदति न, अस्य तु आद्यवयवत्वेनैव एतेन स्थातव्यं यदि एषः टित्। अन्यः कोऽपि अस्ति वयं न जानीमः। अन्यः आदेशः सर्वस्य स्थाने भवतु, अन्त्यस्य स्थाने भवतु, कुत्रापि भवतु, अस्माकं प्रयोजनं नास्ति। परन्तु टित् अस्माकं मम सम्बन्धी अस्ति, एवं किदपि मम सम्बन्धी अस्ति, अतः यत्र अहं तस्य सम्बन्धी अस्मि आद्यन्तौ टकितौ सति मयि सः टित् कस्यापि अनिष्टं कृत्वा स्थातुं न शक्नोति। अनिष्टं कृत्वा नाम स्थानिनम् अपाकृत्य स्थातुं न शक्नोति। सः तस्य अग्रे एव स्थास्यति, किद् यदि अस्ति सः तस्य पृष्ठतः एव स्थास्यति। परन्तु यदि तु सूत्रे आदेशग्रहणं न स्यात् तर्हि तु आदौ अलोन्त्यस्य इत्यस्य प्रवृत्तिः स्यात्। ततः अन्त्यस्य एव अत्र इट् स्यात्। अन्त्यस्य इट् स्यात्, तथापि आदेशः न स्यात्। कुतः? यथा आद्यन्तौ टकितौ इति अस्ति, सूत्रार्थकरणसमये च आदेशः इति नास्ति। अतः अस्य ऋ इत्यस्य ऋ वर्णस्य आद्यवयवत्वेन इट् स्यात्। अतः एतादृशी अनिष्टता यथा न स्यात् तदर्थं तत्र षष्ठीस्थाने योगः इत्यतः षष्ठी यत् पदम् अनुवृत्तं तस्य च अस्माभिः तत्र स्थाने योगत्वं यद् अवगतं तद् स्थानं च तत्र प्रसङ्गश्च तत्र कश्चन निवर्त्यः कश्चन च निवर्तकः यः भवति, नाम एकः स्थानी अपरः च आदेशः भवति इति तादृश अर्थपरम्परया अत्रापि आदेश इति अर्थः सूत्रार्थकरणसमये कर्तव्यः इति
आदेशग्रहणस्य नाम सूत्रार्थकरणसमये आदेशग्रहणस्य एतत् प्रयोजनं भवति इत्यर्थः। ज्ञायते वा न वा? समीचीनम्। इति तु आदेशग्रहणस्य प्रयोजनम्। इदानीं पङ्क्तिं पश्यन्तु, भवतां स्पष्टता जाता स्यात् इति अहं चिन्तयामि। आदेश इति किम्? आर्धधातुकस्येट् नाम आर्धधातुकस्य इट् तृचः ऋकारात् पूर्वः मा भूत् इति भवतु। इदानीम् अपरस्य पदस्य प्रयोजनमुच्यते। नाम अलोन्त्यस्य इत्यत्र अलः इति किमर्थं पठितं तत् पृच्छति किम्? अलः इति किम् इति। अल् च तत्र वर्णपर्यायः इति पूर्वमेव उक्तं। नाम अलः इति तत्र एकवचने उक्तम् इति कृत्वा अल् शब्देन कश्चन एकः वर्णः ग्राह्यः, यः कोऽपि। तत्र यः कोऽपि स्वरोऽपि भवितुम् अर्हति, अथवा यः कोऽपि यत्किमपि व्यञ्जनमपि तत्र भवितुम् अर्हति। समीचीनम्। अतः सूत्रे अलः इति कुतः उच्यते? अन्त्यस्य एतावदेव उच्येत इति उच्यते, परन्तु तथा न भोः। अत्र अलः इत्यपि अपेक्षितम्। अलः यदि नोच्येत, अन्त्यस्य इत्येव उच्येत यदि, तर्हि समस्या अस्ति। का समस्या अस्ति? अनिष्टता भविष्यति। का अनिष्टता भविष्यति इत्येतत् अग्रे कथयति। पश्यन्तु, आदौ पङ्क्तिं पश्यन्तु, ततः समन्वयनं करिष्यामि। पदस्य इति अधिकृत्य विधीयमानं वसु स्रंसु ध्वंस्वनुडहान्दः इति एकं सूत्रं वर्तते। अत्र तु किञ्चित् निर्देशपूर्वकमेव सूत्रमुक्तं। वंसु स्रंस्विति, वस्तुतः समग्रं सूत्रं कथं? वंसु स्रंसु ध्वंस्वनडुहान्दः, एवं रीत्या सूत्रं वर्तते। तर्हि किं कथ्यते? पदस्य इति अधिकृत्य विधीयमानं वसुस्रंसु इति दत्वं परमानडुभ्याम् इत्यत्र अन्त्यस्य कृत्सनस्य पदस्य मा भूत्। अन्त्यस्य कृत्स्नस्य पदस्य मा भूत्। इदानीम् एषा पङ्क्तिः अवगन्तव्या अस्ति। अस्याः पङ्क्तेः अवगमनानन्तरं तत्र अलोन्त्यस्य इत्यस्मिन् सूत्रे अलः इत्यस्य ग्रहणं कुतः कृतम् इति स्पष्टता भवति। तत्र च एषा यदि पङ्क्तिः अवगन्तव्या, तर्हि अत्र यद् उदाहरणम् उक्तं, यच्च सूत्रम् उक्तं, तयोः किञ्चित् अस्माभिः परिचयः प्राप्तव्यः। नाम वसुस्रंसु ध्वंस्वनुडहान्दः इति सूत्रं किं कथयति? कथञ्च परमानडुभ्याम् इति च रूपं तत्र सिद्ध्यति। अतः तदर्थम् आदौ तु तत्र वसुस्रंसु ध्वंस्वनुडहान्दः इत्यस्य सूत्रस्य सामान्येन सरलतया अर्थम् अवगन्तुं प्रयासं कुर्मः। समीचीनं। किमुच्यते? वस्वन्तस्य पदस्य सकारान्तस्य स्रंसु ध्वंसु अपि च अनडुह इत्येतेषां दकारादेशः भवति। समीचीनं। सद्यः अत्र नाम परमानडुभ्याम् इत्यस्य रूपस्य सिद्ध्यर्थं वसुस्रंसु इत्यादिसूत्रस्य यावान् सूत्रार्थः अपेक्षितः अहं तावानेव भवतां कृते सरलतया कथयामि। अत्र एवं भवन्तः अवगच्छन्तु। अनडुह शब्दस्य दः भवति, अर्थात् दकारादेशः भवति। द व्यञ्जनरूपः द वर्णः द इति कस्य भवति? अनडुह इति। अनडुह इति कीदृशः शब्दः? हकारान्तः। ह इति व्यञ्जनं यद् वर्तते महाप्राणरूपं, तस्य ह वर्णस्य स्थाने क्षन्तव्यः। अनडुह इत्यस्य शब्दस्य स्थाने अथवा अनडुह इत्यस्य पदस्य स्थाने तत्र द इति दकारादेशः भवति इति उच्यते। केन?
वसु स्रंसु ध्वंसु अनडुहान् दः तत्र अनडुः शब्दः अपि सूत्रे पठितः अतः अन्ये तत्र धातवः पठिताः तेषां धातूनां तु सद्यः अस्माभिः उदाहरणं न चर्च्यते प्रकृते अपेक्षितमेव उदाहरणं चर्च्यते अस्तु तर्हि रूपसिद्धिं कुर्मः रूपसिद्धिः कस्य किं रूपं किं साधनीयम् इत्येतत् पङ्क्तौ यद् रूपम् उक्तं वर्तते परमानडुभ्याम् इति तत्र प्रथमाविभक्तेः एकवचने कथं रूपं परमनड्वान् इति एवं खलु परमश्चासौ अनड्वांश्च परमनड्वान् अनड्वान् नाम तत्र युवा वृषभः तत्र तृतीया चतुर्थी पञ्चमी वा आसां द्विवचने परमनडुभ्याम् इति रूपं भवति वस्तुतः अनडुभ्याम् इति भवति परन्तु तत्र विशेषणम् एकं दत्तं वर्तते परमौ च एतौ तत्र अनड्वानौ ताभ्यां परमानडुभ्याम् एवं रीत्या तत्र तृतीया चतुर्थी अथवा पञ्चमी या विभक्तिः भवति तस्याः द्विवचनान्तम् इदम् अस्माभिः साधनीयम् अस्ति अस्तु तर्हि कः शब्दः अत्र स्वीकर्तव्यः भवति इति चेत् विशेषणपूर्वकः अत्र शब्दः स्वीक्रियते विशेषणपदम् अत्र किं प्रदत्तं वर्तते इति चेत् परम इति पदं विशेषणपदम् अत्र भवति परम अनडुः सवर्णदीर्घः भवति परमानडुः परमानडुः इति हकारान्तात् शब्दात् तृतीयाविभक्तेः द्विवचने अथवा चतुर्थी द्विवचने अथवा पञ्चमी द्विवचने कः प्रत्ययः भ्याम् इति प्रत्ययः अतः परमनडुः भ्याम् इत्यवस्थायां वसु स्रंसु ध्वंसु इत्यादिना सूत्रेण अनडुः इति यद्वर्तते पदं परमनडुः इत्यस्य अत्र पदसंज्ञा अपि अस्ति कथम् इति चेत् भ्यामी परतः प्रातिपदिकमात्रस्यापि पदसंज्ञा भवति यद्यपि भ्यामन्तस्यापि पदसंज्ञा अस्ति एव भ्यामन्तस्य नाम तत्र भ्यामन्तस्य तु सुप्तिङन्तं पदमित्यनेन पदसंज्ञा वर्तते कुतः यतः भ्याम् इति सुप् वर्तते अतः सुप् यस्य अन्ते तत्सुबन्तम् अतः सुबन्तस्य भ्यामन्तस्यापि पदसंज्ञा वर्तते भ्यामी परतः यत् प्रातिपदिकं वर्तते किं प्रातिपदिकं वर्तते परमानडुः इति हकारान्तं यत् प्रातिपदिकं वर्तते तस्य हकारान्तस्य प्रातिपदिकस्य तत्र पदसंज्ञा भवति सूत्रम् अग्रे पठिष्यते स्वादिष्वसर्वनामस्थाने इति तेन पदसंज्ञा भवति तत्र किञ्चन प्रयोजनमादाय एव तत्र पदसंज्ञा क्रियते समीचीनं तर्हि अग्रे किं भवति वंसु स्रंसु ध्वंसनडुहान्दः इत्यनेन सूत्रेण तत्र परमानडुः इत्यस्य दकारादेशः उच्यते परन्तु सः दकारादेशः सर्वस्यापि अनडुः शब्दस्य स्थाने न भवति अपि तु अनडुः इत्यस्मिन् अपि यः अन्त्यः अल् अस्ति सः अन्त्यः अल् कः वर्तते अन्त्यः अल् वर्तते हकारः तस्य ह वर्णस्य स्थाने एव केवलः एषः दकारादेशः भवति कया परिभाषया अलोन्त्यस्य षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः स्यात् तत्र वसु स्रंसु ध्वंस्वनडुहाम् इति षष्ठीविभक्तिः अस्ति तत्र अतः तया षष्ठ्या अथवा तत् षष्ठ्यन्तपदेन कस्य निर्देशः अत्र क्रियते अनडुः शब्दस्य क्रियते अतः अनडुः शब्दे यः हकारः वर्तते नाम समग्रस्य अनडुः शब्दस्य दकारः भवतु इति उक्तं केन वसुस्रंसु इत्यादिना सूत्रेण परन्तु तत्र अलोन्त्यस्य इति परिभाषया आगत्य नियमः कृतः भोः अत्र सर्वस्य स्थाने न अपि तु षष्ठीनिर्दिष्टः वर्तते अत्र अनडुः इति शब्दः अतः तस्य यः अन्त्यः अल्लः हवर्णः तस्य हवर्णस्य स्थाने एव अत्र दकारः भवति इत्यर्थः एवं किल अतः परम अनडुद्
परमानडुद् इति जायते। नाम हकारस्य स्थाने दकारानन्तरं परमानडुद् भ्याम् इति प्रत्ययः तेन सह आगत्य मिलितः भवति, रूपं सिद्धं भवति परमानडुद्भ्याम् इति। समीचीनम्। इति तु रूपसिद्धिः कृता। वसुस्रंसु इत्यस्य सूत्रस्य अर्थः सामान्येन दृष्टः। परमानडुद्भ्याम् इत्यस्य च अस्माभिः रूपसिद्धिः दृष्टा। अधुना अस्माकं यः सैद्धान्तिकः विचारः अत्र आरब्धः वर्तते, तस्य सैद्धान्तिकस्य विचारस्य अवगमनाय इदानीं प्रवृत्त्युन्मुखैः भाव्यं। कः विचारः प्रचलति स्म? अलः इति किम्? अलः इति यदि नास्ति तर्हि किम्? तर्हि पश्यन्तु, पङ्क्तिं पश्यन्तु किं कथयति। पदस्य इति अधिकृत्य विधीयमानं वसुस्रंस्विति दत्वं। समीचीनं। वसुस्रंसु ध्वंस्वनुडुहान्दः इति यः विधिः, नाम दकारविधानं यद् वर्तते, नाम इदं सूत्रं यद् वर्तते, तत्सूत्रं पदस्य अधिकारे पठितं वर्तते। वयम् अष्टाध्याय्याम् अग्रे गत्वा तत्र पदस्य इति अधिकारं द्रक्ष्यामः, अधिकारसूत्रं द्रक्ष्यामः। समीचीनं। तर्हि सः अधिकारः अथवा पदस्य इति अधिकारसूत्रम् अत्रापि अनुवर्तते। क्व? वसुस्रंसु ध्वंस्वनुडुहान्दः। समीचीनं। तर्हि कथयति पदस्य इति अधिकृत्य विधीयमानं वसुस्रंसु इति दत्वं परम अनडुद्भ्याम् इत्यत्र अन्त्यस्य कृत्सनस्य पदस्य मा भूत्। नाम यदि अत्र अलोन्त्यस्य इत्यत्र अलः इति नोच्येत तर्हि परिभाषा कीयती स्यात्? अन्त्यस्य तावती एव स्यात्। तर्हि अत्र षष्ठी श्रवणेन क्व? वसुस्रंसु ध्वंस्वनुडुहाम् इति षष्ठी श्रवणेन अलोन्त्यस्य इति परिभाषा अत्र आगत्य उपतिष्ठेत्, उपतिष्ठेत, उपतिष्ठते एव किल। षष्ठीस्थाने योगः इति आदौ आयाति, परन्तु तस्याः अपि नियामिका एषा अलोन्त्यस्य इत्यपि आगच्छत्येव। समीचीनं। सर्वत्र नागच्छति। यत्र अन्त्यः ग्राह्यः वा न वा इति एतादृशः प्रसङ्गः नास्ति। यथा इकः दध्यत्तर इत्यत्र दधि इकारस्य इकः स्थाने यण इति उक्तः, तावदेव। तत्र अन्त्यप्रसङ्गः नास्ति। समीचीनं। परन्तु यत्र यत्र अन्त्यस्य विषये अथवा सर्वस्य विषये, समग्रस्य पदस्य विषये आदेशः भवतु वा, अन्त्यस्य आदेशः भवतु वा इति एतादृशस्थाने तु सा परिभाषा आगत्य कथयति स्थाने योगा भवतु इति। यद्यपि अस्मिन् विषये अस्माभिः एका विशिष्टा परिभाषा अग्रेपि पठनीया वर्तते, अनेकाल्शित् सर्वस्य, परन्तु सा यदा आगमिष्यति तदा द्रक्ष्यामः। सद्यः अत्रैव बुद्धिः। एवं तर्हि प्रकृते इदानीं सूत्रं कियद् वर्तते? अन्त्यस्य। पूर्वं कियद् सूत्रं किम् आसीत्? अलोन्त्यस्य। इदानीं सूत्रं किं वर्तते? अन्त्यस्य इति। तर्हि अन्त्यस्य इत्येतावदेव अधुना परिभाषासूत्रं वर्तते। ततः षष्ठ्यन्तं पदं किं वर्तते? वसुस्रंसु ध्वंसनुडुहाम्। तर्हि अस्य अन्त्यस्य तेन षष्ठ्यन्तपदेन सह एकवाक्यता भवति, नाम अस्य अन्वयः तत्र भवति, अस्य सम्बन्धः तत्र भवति। ततः तत्र पदस्य अधिकारः वर्तते। तर्हि पदस्य इति अपि अधिकारः तत्र आगत्य तत्र सम्मिलितः भवति। अतः तत्र वयं आहत्य सूत्रार्थम् इत्थं करिष्यामः। नाम इत्थं सूत्रार्थः लप्स्यते यत् अन्त्यस्य अनडुह इति पदस्य स्थाने द स्यात् इति अर्थः भविष्यति। यदि परिभाषा एतावती एव अस्ति, कियति? अन्त्यस्य, तत्र अलः इति नास्ति। कुतः? यतः तत्र पदस्य इत्यस्य अपि अधिकारः वर्तते। क्व? वसुस्रंसु इत्यत्र पदस्य इत्यस्य अपि अधिकारः वर्तते। ततः अलोन्त्य इति क्षन्तव्यः, अन्त्यस्य इत्यपि परिभाषा तत्र उपस्थिता। अनडुः इति पदं तु अस्ति एव। कुतः? भ्यामि परतः स्वादिषु सर्वनामस्थाने इत्यनेन तस्य पदसंज्ञा अस्ति एव। अतः अन्त्यस्य अनडुः इत्यस्य पदस्य द स्यात्। तथा चेत् का स्थितिः लप्स्यते? परम द भ्यां,
परमद्भ्याम् इति अनिष्टः प्रयोगः लप्स्यते। प्रयोगः परमद्भ्याम् इति नापेक्षितः। प्रयोगस्तु परमानडुद्भ्याम् इत्येव प्रयोगः अपेक्षितः। समीचीनम्। अतः तत्र समग्रस्य पदस्य अनडुः इत्यस्य समग्रस्य पदस्य स्थाने दकारादेशः यथा न स्यात्, अपि तु अनडुः इत्यत्रापि अन्त्यः यः अल् वर्तते ह तस्य स्थाने एव तत्र दकारादेशः भवतु। एतदर्थम् अलोन्त्यस्य इति परिभाषायाम् अलः इत्यस्य पदस्य ग्रहणं कर्तव्यम् एव। समीचीनम्। इदानीं भवन्तः पङ्क्तिं पठन्तु, पुनः भवतां पङ्क्तेः स्पष्टता भविष्यति। किं कथितम्? अलः इति किं पदस्य इति अधिकृत्य विधीयमानं वसुस्रंस्विति दत्वं परमानडुभ्याम् इत्यत्र अन्त्यस्य कृत्स्नस्य नाम समग्रस्य कस्य पदस्य कस्य अनडुः इत्यस्य समग्रस्यापि पदस्य मा भूत् इति। अपि च अत्र अन्त्यमपि अस्ति एव। किम्? अनडुः इति अन्त्यम् अस्ति। कस्य अन्त्यं वर्तते? अनडुः इति पदं कस्य पदस्य अन्त्यं वर्तते? परमानडुः इत्यस्य पदस्य अन्त्यं वर्तते परमनडुः इति। अन्त्यं किं? पदं। यदि अलः गणना कर्तव्या तर्हि तु अन्त्यः अलः। पदस्य यदि गणना कर्तव्या तर्हि अत्र द्वयोः पदयोः समासः जातः वर्तते, परमा अपि च अनडुः इति। अतः अनडुः एव अत्र अन्त्यपदत्वेन उपतिष्ठेत यदि अलः इति न गृहीतं स्यात्। क्व अलोन्त्यस्य इत्यस्यां परिभाषायां ज्ञायते इति एतावान् विशेषः अलोन्त्यस्य इति अस्याः परिभाषायाः वर्तते। परिभाषासु सूक्ष्मः विचारः भवति, अतः पुनः पुनः उच्यते। अत्र अतीव उपस्थित्या बुद्ध्या अस्माभिः अवगमनं कर्तव्यं, पौनःपुन्येन च अवगमनं कर्तव्यं। तेन अग्रे यत् अस्माभिः पठिष्यते शास्त्रं तत्र स्पष्टता भविष्यति अग्रिमेषु प्रकरणेषु। एवञ्च तत्र एतावान् विशेषः भवति अस्मिन् सूत्रे। इदानीम् अग्रिमं सूत्रं वयं प्रवेक्ष्यामः। अग्रिमं सूत्रं भवति तत्र निच्चा इति। निच्चा इत्यस्मिन् सूत्रे द्वे पदे स्तः। नित् इति एकं पदं, चा इति द्वितीयं पदं। नित् इति प्रथमाविभक्तेः एकवचनान्तम् अस्ति। चा इति च अव्ययपदम् अस्ति। नित् इत्यत्र विग्रहः कथं कर्तव्यः इति चेत् न इत् यस्य सः नित्, एवं रीत्या अत्र विग्रहः प्रदर्शनीयः। अस्तु। अत्र अलोन्त्यस्य इति समग्रमेव अनुवर्तते। समीचीनं। षष्ठीस्थाने योगः इत्यतः षष्ठी इत्यनुवर्तते। समीचीनम्। अष्टाध्याय्याः क्रमः अपि पुरतः स्थापनीयः। तत्र सूत्राणि कथम्? आद्यन्तौ टकितौ मिदजोऽन्त्यात् परः एचिघ्रस्वादेशे षष्ठीस्थाने योगास्थानेऽन्तरतमः उरण्रपरः अलोन्त्यस्य निच्चा इतः ततः आदेः परस्य तत्तु अग्रे पठिष्यते। ततः अनेकाल्शित् सर्वस्य, एवं रीत्या इमाः परिभाषाः अस्माभिः अत्र पठनीयाः वर्तन्ते। समीचीनम्। अस्तु। सद्यः तु निच्चा इति प्रकृतमनुसरामः। कथयति, व्याख्याता कथयति, ङकारः इत् यस्य सः ङित्, एवं किल।
अग्रे कथयति अलोन्त्यस्य इत्यनुवर्तते। तद् उक्तमेव। तदाह किमाह अयमपि इति सूत्रार्थः द्रष्टव्यः। सूत्रार्थकरणसमये किमुक्तम्? अयमपि अन्त्यस्य एव स्यात् इति। अयं नाम अयं कः? अयं नाम अयं ङित्। तत्र व्याख्याता कथयन् अस्ति, पश्यन्तु। ङिदपि इत्यर्थः नाम ङित् अपि इत्यर्थः। नाम अयं ङित् अपि अन्त्यस्य एव आदेशः भवति इत्यर्थः। अयं ङिदपि अन्त्यस्य एव आदेशः भवति इत्यर्थः। एवं किल? अतः तत्र यथा अलोन्त्यस्य नाम षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः भवति, तद्वत् ङिदादेशः यदि कोऽपि वर्तते, अवगम्यते वा? ङिदादेशः यदि कोऽपि वर्तते तर्हि सः अपि अन्त्यस्य स्थाने एव भवति। अत्रापि नाम षष्ठीनिर्दिष्टस्य यः ङिदादेशः, वस्तुतः सूत्रार्थः इत्थम् अवगन्तव्यः। षष्ठीनिर्दिष्टस्य यः ङिदादेशः, सः ङिदादेशः अन्त्यस्य एव भवति, नाम अन्त्यस्य स्थाने एव भवति, सः अन्त्यस्य अलः स्थाने एव भवति इति। समीचीनम्। अग्रे पठामः। अवं तातं अनं इत्यादिः आदेशः उदाहरणम्। तत्र अग्रे अवं इति आदेशविधायकं सूत्रं पठिष्यते। किम्? तत्र अवं स्फोटायनस्य इति। ततश्च तातं आदेश अवं यः पठितः सः कीदृशः? ङित्। एवमेव तातङ् आदेशविधायकमपि एकं सूत्रं वर्तते, तुह्योस्तातङ्गाशिष्यन्यतरस्याम् इति। अपि च एवमेव तादृशम् अनङ् इति विधायकमपि, अनङ् इति आदेशविधायकमपि सूत्रं पठिष्यते अग्रे। अनङ् सौ इति सखिशब्दस्य सौ परतः अनङ् इति अयम् आदेशो भवति इति तेन उच्यते। समीचीनम्। एवञ्च अत्र एवं रीत्या तत्र इमानि उदाहरणानि भवन्ति। इदानीम् एते तु आदेशाः परिगणिताः, उदाहरणानि तु अस्माभिः अत्र स्वीकर्तव्यानि वर्तन्ते। वयम् एकमेकम् उदाहरणं स्वीकरिष्यामः। अवं तातं अनङ् इत्यत्र एकमेकम् उदाहरणं स्वीकृत्य तत्र ततः अग्रिमं विषयं वयं चर्चयिष्यामः। अत्र वयम् अवङः अनङश्च उदाहरणं रक्ष्यामः। विचारस्तु तातङः अपि करिष्यामः, परन्तु तातङ् अत्र उदाहरणं न भवति। अत्र व्याख्यातुः कश्चन दोषः जातः वा अथवा सामान्येन एषः उक्तवान् वा इति भवितुमर्हति। वस्तुतः तातङ् इति उदाहरणं न भवति। किमर्थं न भवति तद् अग्रे कथयिष्यामि। आदौ अवङः उदाहरणं द्रक्ष्यामः। उदाहरणमस्ति गवाग्रं। समीचीनं। स्थितिः का? गो अग्रं। गो अग्रम् अथवा गो अग्र इत्यवस्थायां गो इत्यस्य शब्दस्य स्थाने अवङ् आदेशः उच्यते। केन सूत्रेण? अवङ् स्फोटायनस्य इत्यनेन सूत्रेण। अतः तत्र गो शब्दस्य स्थाने सः अवङ् आदेशः उच्यते इति स्मर्तव्यम्। परन्तु समग्रस्य अवङः किम् अवशिष्यते? अव। कः अवशिष्यते? अव। परन्तु समग्रस्य गो शब्दस्य स्थाने यदि अवङादेशः कृतः तर्हि गवाग्रमिति रूपं लप्स्यते वा? नैव लप्स्यते। तर्हि किं लप्स्यते? अव अग्रम् अवाग्रम् इति रूपं लप्स्यते। अवाग्रमिति अपेक्षितं वा? नैव खलु। किमपेक्षितं? गवाग्रमपेक्षितं। गवाग्रं कदा लप्स्यते? यदा गोशब्दे विद्यमानः यः अन्त्यः वर्णः अस्ति ओकारः, तस्य ओ वर्णस्य स्थाने एव यदा अवङादेशः भविष्यति तदैव। ततः का स्थितिः लप्स्यते? ग अव अग्रं मेलनेन
गव अग्रं सवर्णदीर्घः भवति गवाग्रम् इति रूपं सिद्ध्यति। एवं किल? तर्हि एषः अन्त्यः आदेशः कस्य स्थाने कृतः? ओकारस्य स्थाने कृतः। केन उक्तं? ङिच्च इत्यनेन उक्तं। नाम यः आदेशः अस्ति अत्र सः कीदृशः वर्तते? सः ङित् वर्तते। ङकारः इत्यस्य सः ङित्। अतः ङित्वात् अयमादेशः यस्य उक्तः तस्य अन्त्यस्य एव अलः स्थाने भवति। यतः अलोन्त्यस्य इति अनुवर्तते एव खलु। अतः गो इत्यस्य उक्तः, अतः तस्य स्थाने तस्य अन्त्यस्य अलः स्थाने एव अयमादेशः भवति। अत एव गवाग्रमिति रूपं सिद्ध्यति। अत्र भवतां बुद्धौ शङ्का स्यात्, इदं कार्यं तु अलोन्त्यस्य इति सूत्रमपि कर्तुं शक्नोति स्म भोः। षष्ठीनिर्दिष्टस्य अन्त्यस्य अल आदेशः स्यात्, एवं खलु। तत्र अवङ्स्फोटायनस्य इत्यत्र गोः इति षष्ठ्यन्तम् अनुवर्तते। गोः पदान्तादति, तत्र गोः इति सर्वत्र विभाषा गोः, सत्यं सर्वत्र विभाषा गोः इत्यतः गोः इति अनुवर्तते, एवं खलु। तच्च षष्ठ्यन्तम्, अतः षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात्। सन्धिप्रकरणे विस्तरेण पठिष्यामः। अतः षष्ठीनिर्दिष्टं किं? गो, गो इति शब्दः, तस्य अन्त्यस्य आदेशः स्यात्। अतः तत्तु अलोन्त्यस्य इत्यनेनैव सिद्ध्यति स्म खलु। किमर्थं ङिच्च इति सूत्रमपेक्षितम् इति चेत् ज्ञास्यते, अग्रे ज्ञास्यते। एषा शङ्का यदि मम कथनानन्तरं भवताम् उत्पन्ना मनसि, तर्हि अपि बुद्धौ स्थापयन्तु एतां शङ्कां। यदि पूर्वमेव उत्पन्ना आसीत् तर्हि अपि बुद्धौ स्थापयन्तु। अचिरेण अत्रैव अस्मिन् सूत्रे एव मूले एव स्पष्टी भविष्यति अस्य आवश्यकता। नाम किमर्थं ङिच्च इत्यनेन एव अत्र अन्त्यादेशः वक्तव्यः, किमर्थम् अलोन्त्यस्य इत्यनेन न वक्तव्यः इति। यद्यपि कार्यम् उभयोः समानं, तथापि ङिच्च इत्यनेन एव अन्त्यादेशः वक्तव्यः, अलोन्त्यस्य इत्यनेन न। कुतः? तत्तु अग्रे ज्ञास्यते। तातङ् इति यत् परिगणनं कृतं व्याख्याता, तत्तु न युज्यते। कुतः न युज्यते? तदहं कथयामि। उदाहरणं ददामि, भवन्तः स्वयमेव अवगमिष्यन्ति। तत्र भूधातोः लोटलकारे प्रथमपुरुषे एकवचने च किं रूपं भवति? भवतु। आशीर्वादार्थे तत्र विशिष्टम् एकं रूपं भवति। किं रूपं भवति? भवतात्। किं रूपं भवति? भवतात्। प्रथमपुरुषस्य एकवचने एव तद्, विकल्पेन, विकल्पस्तु न, परन्तु आशिषि तत्र भवतात् इति रूपं। सामान्य आज्ञादिषु तु भवतु इत्येव रूपम्। आशीर्वादश्चेत् तत्र भवतात् इति भवति। कथं भवतात् भवति? तत्र भूधातुः शप् धातोः गुणः अवादेशे सति भव, एतावद् रूपं तु उभयत्र, एतावान् भागः तु उभयत्र समानः। भवतु इत्यत्रापि भवतात् इत्यत्रापि। तत्र भवतु इति एतावत्पर्यन्तम् आदौ निर्मीयते क्रियापदं। कथं निर्मीयते? अग्रे स्पष्टी भविष्यति। तर्हि भवतु इत्यत्र यः तु अस्ति खलु, तु इति, तस्य तोः स्थाने तातङ् भवति। तातङः ङकारस्य इतसंज्ञा भवति। तकारोत्तरवर्तीयः अकारः वर्तते, सः अपि तत्र उच्चारणार्थः भवति। तात् इति अवशिष्यते। किम् अवशिष्यते? तात्। तकारान्तः अस्ति सः आदेशः त इति। ङकारस्तु तत्र इतसंज्ञकः इति चेत् सः आदेशः तु इत्यस्य स्थाने उक्तः। केन सूत्रेण? तुह्योस्तातङ्शिष्यन्यतरस्याम् इत्यनेन। एवं वा न वा? तर्हि तत्र तु इत्यस्य तातङ् इति आदेशः उक्तः। तर्हि तातङ् इति तु ङित् अस्ति खलु। ङित् यदि अस्ति तर्हि कस्य उक्तः? तु इत्यस्य उक्तः। तर्हि तु इत्यत्र अन्त्यः अल्कः इति चेत् उकारः। तर्हि अन्त्यस्य उकारस्य स्थाने एव खलु तातङ् भवेत्, वा न वा?
तर्हि भवत् तात् मेलनेन भवत्तात् इति रूपं स्यात्। परन्तु रूपं किम् किं रूपम् अस्माकम् अपेक्षितमस्ति? भवतात् इति, नाम तकारद्वयवत् रूपम् अपेक्षितमस्ति। तकारद्वयवान् प्रयोगः अपेक्षितः भवतात्। ता इत्यत्र एकः तकारः, अन्ते विद्यमानः एकः तकारः। यदि अन्त्यस्य एव उकारस्य स्थाने तात् विधीयते तर्हि तृतीयः अपि तकारः तत्र विशिष्टः भवति। तु इत्यस्य एकः तकारः पुनः तात् इति, तर्हि समग्रे अपि रूपे कति तकाराः भविष्यन्ति? त्रीणि। भवत्तात् इति अर्थात् तत्र वकारोत्तरवर्ती यः अकारः, ततः परं तकारद्वयं श्रोष्यते। अपेक्षितस्तु तत्र एकः एव तकारः। भवतात् इत्येव प्रयोगः अपेक्षितः, भवत्तात् इति प्रयोगः नापेक्षितः। अतः तातञ्च तत्रैव भवति, अन्यत्र न भवति। तुह्योस्तातङ्गाशिष्यन्यत्र स्याम् इति सूत्रस्थः विषयः एव तातङ्, अन्यत्र न भवति। एवं तर्हि अत्र अन्त्यस्य अलः स्थाने यदि तातङ् स्यात् तर्हि एवं रीत्या अनिष्टता स्यात्। अतः अत्र ङिच् इति न प्रवर्तते। किमर्थं न प्रवर्तते तत्तु मया अधुना न उच्यते। तत्तु वयं तिङन्ताधिकारे भूधातोः पठनसमये तत्रापि लोटलकारे तत्रापि एरुः इति सूत्रं पठित्वा तुह्योस्तातङ्गाशिष्यन्यतरस्याम् इति सूत्रपठनवेलायां पठिष्यामः यत् तातङ् इति ङित् सन् अपि तातङि ङिति सति अपि ङिच्च इति परिभाषा तत्र नोपतिष्ठते। कुतः न उपतिष्ठते? तत्र शास्त्रार्थः वर्तते, विभिन्नाः युक्तयः वर्तन्ते, ततः पूर्वम् अस्माभिः बहु श्रोतव्यं, बहु अध्येतव्यं च वर्तते। समीचीनं। परन्तु अतः नाम तातङः सन्दर्भे ङिच्च इति न प्रवर्तते। अन्ये ये ङितः सन्ति तत्र प्रवर्तते। यथा अनङ्, अधुनैव अस्माभिः दृष्टम् उदाहरणम्। अधुनैव द्रक्ष्यते च किं क्षन्तव्यः, अधुनैव दृष्टम् अवङ् गवाग्रम् इति तत्र प्रवर्तते। अधुनैव च द्रक्ष्यते उदाहरणं किम्, अनङः उदाहरणं द्रक्ष्यते, वदिष्यामि। एवं खलु? तर्हि अन्यत्र सर्वत्र ङिच्च प्रवर्तते, परन्तु तातङः विषये न प्रवर्तते। अतः व्याख्यात्रा अत्र तातङः ग्रहणं यद् कृतं तन्न युज्यते। अतः भवन्तः निश्चयेन तत्र एतं तातङम् अत्र पादटिप्पणीम् आदाय लेखितुं शक्नुमः। अत्रत्यः विषयः तिङन्तप्रकरणे तुह्योस्तातङादिसूत्रपठनसमये ज्ञास्यते। अधुनैव भवतां सविधे तिङन्ताधिकारस्थः भागः कौमुद्याः यदि अस्ति तर्हि तत्रैव भवन्तः पादटिप्पणीं कृत्वा तत्रैव लेखितुं शक्नुवन्ति। गत्वा यत् तातङ् इति अस्माभिः नाम परिभाषाप्रकरणे ङिच्च इत्यत्र व्याख्यायां यत् तातङ् ग्रहणं कृतं तत् सङ्गतं नास्ति, तद् अस्माभिः तुह्योस्तातङ्गा इति सूत्रपठनवेलायां ज्ञातव्यम् अस्ति। अर्थात् तुह्योस्तातङ्गा इति सूत्रपठनसमये अस्माभिः परिभाषाप्रकरणे ङिच्च इत्यस्य व्याख्याने गत्वा पुनः परिष्कारः कर्तव्यः अस्ति। समग्रः विषयः अवगन्तव्यः अस्ति। किमर्थं तत्र तातङ् न पठनीयं, तातङः तत्र असङ्गतिः कुतः अस्ति इति अस्माभिः सम्यक्तया पूर्णतया ज्ञातव्यं वर्तते। यद्यपि ज्ञातमेव अधुनापि, परन्तु कथं तत्र ङिच्च न प्रवर्तते तातङः विषये इति तु तत्रैव ज्ञास्यते। तदधुना नोच्यते। परन्तु व्याख्यात्रा अत्र कश्चन दोषः आचरितः इति तु निश्चप्रचं, तत्र तु सन्देहो नास्ति। अस्तु, सामान्येन उक्तवान् चेदपि कथं वक्तुं शक्यते सामान्येनापि तातङः विषये ङिच्च न प्रवर्तते एव खलु। अन्यथा तत्र भवत्तात् इत्यादीनि रूपाणि स्युः खलु। या आपत्तिः मया भवतां पुरतः उपस्थापिता एव, सा आपत्तिः स्यादेव किल। अतः अत्र किञ्चित् परिष्कारः कर्तव्यः अस्ति। पूर्णतया तु पश्चात् ज्ञास्यते। भवतु, इदानीम् अनङः एकम् उदाहरणं द्रक्ष्यामः।
सूत्रं मया उक्तम् अनङ्सौ इति। किमुच्यते? सखिशब्दस्य सौ परतः अनङादेशः भवति इत्यर्थः। सखिशब्दः अस्ति इकारान्तः, एवं खलु? तस्मात् सुप्रत्यये परतः तत्र पुल्लिङ्गस्थः अयं शब्दः ह्रस्व इकारान्तः, दीर्घ ईकारान्तस्तु स्त्रीलिङ्गे सखी इति नदीवत् रूपाणि। अत्र पुल्लिङ्गे विशिष्टा व्यवस्था भवति सखिशब्दविषये। तां च विशिष्टां व्यवस्थां वयं शब्दाधिकारप्रकरणे अपि स्फुटां करिष्यामः। एवञ्च अत्र सखि इत्यस्मात् शब्दात् तत्र सुप्रत्ययः सखि सु, ततः सखि इत्यत्र विद्यमानः यः इकारः तस्य इकारस्य स्थाने अनङादेशः भवति। कुतः भवति? परिभाषा अस्ति। का अस्ति? ङिच्च। अनङ् इति ङिदादेशः वर्तते, तस्य ङकारस्य इति संज्ञा अकारः उच्चारणार्थः। अन् इति अवशिष्यते। कः अवशिष्यते? अन्। सः यद्यपि अनङ्सौ इत्यनेन समग्रस्य सखिशब्दस्य स्थाने प्राप्तः, परन्तु समग्रस्य सखिशब्दस्य स्थाने नापेक्षितः, तर्हि तु सखा इति रूपमेव न भविष्यति। परन्तु सखिशब्दे अपि अन्त्यः यः अल् वर्तते, षष्ठीनिर्दिष्टस्य अन्त्यस्य एव अलः, तत्र सख्युर्यः इत्यस्मात् सख्युः इति अनुवर्तते षष्ठ्यन्तं। सख्युर्यः इति न, अन्यस्मात् कस्माच्चित् सूत्रात् सख्युः इति षष्ठ्यन्तम् अनुवर्तते। नाम सख्युः अनङ् भवेत् इति तस्य अर्थः, नाम सखिशब्दस्य अनङ् भवेत् इति अर्थः फलति अत्र। तर्हि षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात् इति ङिच्च इत्यनेन उच्यते। तर्हि अत्र सखि इत्यस्मिन्नपि अन्त्यः यः इकारः अस्ति तस्य एव अनङादेशः भवति। कुतः? ङित्वात्। कुतः? केन? ङिच्च इत्यनेन। का स्थितिः जायते? सख् अन् सु मेलनेन किं जायते? सखन्सु। सखन्सु इत्यवस्थायां तत्र उपधादीर्घः भवति सर्वनामस्थाने च सम्बुद्धौ। सखान् सु हल्याभ्यो दीर्घात् सुतिस्य पृक्तं हलित्यनेन सूत्रेण सोर्लोपः। सखान् न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः। सखा इति रूपं लभ्यते। सखा सखायौ सखायः इति अन्यानि रूपाणि तु शब्दाधिकारे स्पष्टीभविष्यन्ति। सद्यः अत्र अनङः एकम् उदाहरणं द्रष्टव्यमासीत्। नाम ङिच्च इति परिभाषात्वेन अनङ् इति ङिदादेशस्य उदाहरणं द्रष्टव्यमासीत्, अतः सखा इति एकम् उदाहरणं भवतां पुरतः उदाहृतं। समीचीनम्। अतः ङिच्च अत्रापि भवतां शङ्का सा समाना एव स्यात्, यथा गवाग्रम् इत्यत्र आसीत्। किं भोः, षष्ठीनिर्दिष्टस्य अन्त्यस्य एव अलः आदेशः कर्तव्यः खलु? सखि इत्यत्र अन्त्यस्य इकारस्य स्थाने एव खलु आदेशः कर्तव्यः। अतः तत्र अन्त्यस्य एव भवतु नाम तद् नाम अलोन्त्यस्य इत्यनया परिभाषया एव भवतु तद्। किमर्थं तत्र ङिच्च इति अपेक्षितम् इति चेत् तस्य तु समाधानम् इदानीम् अग्रे अचिरेण भविष्यति। अचिरेण तस्य स्पष्टता अग्रे भविष्यति। समीचीनं। तदेव अग्रे कथयन् पश्यन्तु। ननु अलोन्त्यस्य इति पूर्वसूत्रेण एव सिद्धे किमर्थमिदम् इत्यतः नाम पूर्वसूत्रेणैव सिद्ध्यति खलु अलोन्त्यस्य इत्यनेनैव सर्वं सिद्ध्यति इदम्। अतः किमर्थमिदं सूत्रम् इत्यतः किमाह सर्वस्येति मूले पश्यन्तु सर्वस्य इत्यस्यापवादः इति पठितम्। अतः सर्वस्य इत्यतः आरभ्य वयं श्वः द्रक्ष्यामः। नाम ङिच्च इत्यस्य सूत्रस्य किं चारितार्थ्यं वर्तते, किमर्थम् इदं सूत्रं वर्तते इत्यतः विचारः श्वः करिष्यते। अग्रे कश्चन विशेषः अस्ति। अस्माभिः ङिच्च अनेकार्षित् सर्वस्य इति सूत्रद्वयम् आदाय अपवादलक्षणमपि ज्ञातव्यं वर्तते। को नाम अपवादः इति सूक्ष्मतया व्याख्याता अस्माकं कृते अग्रिमे पाठे बोधयिष्यति। अतः वयं तत्रैव श्रोष्यामः।
अन्येपि विषयाः ज्ञातव्याः सन्ति। ततः मन्दं मन्दम् अग्रे अस्मिन् परिभाषाप्रकरणे अस्माभिः वर्धनीयं वर्तते। एवञ्च पाठस्य उपसंहारः अत्रैव क्रियते। अत्रैव मङ्गलं मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इति इत्थम् अस्य परिभाषाप्रकरणस्य 14 पाठः अपि समाप्तिं गतः, सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।